अथ चतुष्षष्टितमः सर्गः। स दीनो दीनया वाचा लक्ष्मणम् वाक्यमब्रवीत्। शीघ्रम् लक्ष्मण जानीहि गत्वा गोदावरीम् नदीम्। अपि गोदावरीम् सीता पद्मान्यानयितुम् गता। एवमुक्तस्तु रामेण लक्ष्मणः पुनरेव हि। नदीम् गोदावरीम् रम्याम् जगामलघुविक्रमः। ताम् लक्ष्मणस्तीर्थवतीम् विचित्वा राममब्रवीत्। नैनाम् पश्यामि तीर्थेषु क्रोशतो न शृणोति मे। कम् नु सा देशमापन्ना वैदेही क्लेशनाशिनी। न हि तम् वेद्मि वै राम यत्र सा तनुमध्यमा। लक्ष्मणस्य वचः श्रुत्वा दीनः सन्तापमोहितः रामः समभिचक्राम स्वयम् गोदावरीम् नदीम्। सतामुपस्थितो रामः क्व सीतेत्येवमब्रवीत्। भूतानि राक्षसेन्द्रेण वधार्हेण हृतामपि। न ताम् शशंसू रामाय तथा गोदावरी नदी। ततः प्रचोदिता भूतैः शंस चास्मै प्रियामिति। न च साह्यवदत्सीताम् पृष्टा रामेण शोचता। रावणस्य च तद्रूपम् कर्मापि च दुरात्मनः। ध्यात्वा भयात्तु वैदेहीम् सा नदी न शशंसः। निराशस्तु तया नद्या सीताया दर्शने कृतः। उवाच रामः सौमित्रिम् सीता दर्शनकर्षितः। एषा गोदावरी सौम्य किञ्चिन्न प्रतिभाषते। किम् नु लक्ष्मण वक्ष्यामि समेत्य जनकम् वचः। मातरम् चैव वैदेह्या विना तामहमप्रियम्। या मे राज्यविहीनस्य वने वन्येन जीवतः। सर्वम् व्यपानयच्छोकम् वैदेही क्वनु सा गता। ज्ञातिवर्गविहीनस्य वैदेहीमप्यपश्यतः। मन्ये दीर्घा भविष्यन्ति रात्रयो मम जाग्रतः। मन्दाकिनीम् जनस्थानमिमम् प्रस्रवणम् गिरिम्। सर्वाण्यनुचरिष्यामि यदि सीता हि लभ्यते। एते महामृगा वीरमामीक्षन्ते पुनः पुनः। वक्तुकामा इह हि मे इङ्गितान्युपलक्ष्ये। तांस्तु दृष्ट्वा नरव्याघ्रो राघवः प्रत्युवाचः। क्व सीतेति निरीक्षन् वै बाष्पसमृद्धया गिरा। एवमुक्ता नरेन्द्रेण ते मृगाः सहसोत्थिताः। दक्षिणाभिमुखाः सर्वे दर्शयन्तो नभस्थलम्। मैथिली ह्रियमाणा सा दिशम् यामभ्यपद्यत। तेन मार्गेण गच्छन्तो निरीक्षन्ते नराधिपम्। येन मार्गम् च भूमिम् च निरीक्षन्ते स्म ते मृगाः। पुनर्नदन्तो गच्छन्ति लक्ष्मणेनोपलक्षिताः। तेषाम् वचन सर्वस्वम् लक्षयामास चेङ्गितम्। उवाच लक्ष्मणो धीमान् ज्येष्ठम् भ्रातरमार्तवत्। क्व सीतेति त्वया पृष्टा यथे मे सहसोत्थिताः। दर्शयन्ति क्षितिम् चैव दक्षिणाम् च दिशम् मृगाः। साधु गच्छावहे देव दिशमेताम् च नैरृतीम्। यदि तस्यागमः कश्चिदार्यावासाथ लक्ष्यते। बाढमित्येव काकुत्स्थः प्रस्थितो दक्षिणाम् दिशम्। लक्ष्मणानुगतः श्रीमान् वीक्षमाणो वसुन्धरा। एवम् सम्भाषमाणौ तावन्योन्यम् भ्रातरावुभौ। वसुन्धरायाम् पतितपुष्पमार्गमपश्यताम्। पुष्पवृष्टिम् निपतिताम् दृष्ट्वा रामो महीतले। उवाच लक्ष्मणम् वीरो दुःखितो दुःखितम् वचः। अभिजानामि पुष्पाणि तानीमानीह लक्ष्मण। अपि नद्धानि वैदेह्या मया दत्तानि कानने। मन्ये सूर्यश्च वायुश्च मेदिनी च यशस्विनी। अभिरक्षन्ति पुष्पाणि प्रकुर्वन्तो मम प्रियम्। एवमुक्त्वा महाबाहुर्लक्ष्मणम् पुरुषर्षभम्। उवाच रामो धर्मात्मा गिरिम् प्रस्रवणाकुलम्। कच्चित् क्षितिभृताम् नाथ दृष्टा सर्वाङ्गसुन्दरी। रामारम्ये वनोद्देशे मया विरहिता त्वया।
क्रुद्धो ब्रवीद्गिरिम् तत्र सिंहः क्षुद्रमृगम् यथा ताम् हेमवर्णाम् हेमाङ्गीम् सीताम् दर्शय पर्वत यावत् सानूनि सर्वाणि न ते विध्वंसयाम्यहम् एवमुक्तस्तु रामेण पर्वतो मैथिलीम् प्रति दर्शयन्निव ताम् सीताम् नादर्शयत राघवे ततो दाशरथी राम उवाच च शिलोच्चयम् मम बाणाग्निनिर्दग्धो भस्मीभूतो भविष्यसि असेव्यः सर्वतश्चैव निस्तृणद्रुमपल्लवः इमाम् वासरितम् चाद्य शोषयिष्यामि लक्ष्मण यदि नाख्याति मे सीतामद्य चन्द्रनिभाननाम् एवम् प्ररुषितो रामो दिधक्षन्निव चक्षुषा ददर्श भूमौ निष्क्रान्तम् राक्षसस्य पदम् महत् त्रस्ताया रामकाङ्क्षिण्याः प्रधावन्त्या इतस्ततः राक्षसेनानुसृप्ताया वैदेह्याश्च पदानि तु ससमीक्ष्य परिक्रान्तम् सीताया राक्षसस्य च भग्नम् धनुश्च तूणी च विकीर्णम् बहुधा रथम् सम्भ्रान्तहृदयो रामः शशंस भ्रातरम् प्रियम् पश्य लक्ष्मण वैदेह्या कीर्णाः कनकबिन्दवः भूषणानाम् हि सौमित्रे माल्यानि विविधानि च तप्तबिन्दुनिकाशैश्च चित्रैः क्षतजबिन्दुभिः आवृतम् पश्य सौमित्रे सर्वतो धरणीतलम् मन्ये लक्ष्मण वैदेही राक्षसैः कामरूपिभिः भित्त्वा भित्त्वा विभक्ता वा भक्षिता वा भविष्यति तस्या निमित्तम् सीताया द्वयोर्विवदमानयोः बभूव युद्धम् सौमित्रे घोरम् राक्षसयोरिह मुक्तामणिचितम् चेदम् रमणीयम् विभूषितम् धरण्याम् पतितम् सौम्य कस्य भग्नम् महद्धनुः राक्षसानामिदम् वत्ससुराणामथवापि वा तरुणादित्यसङ्काशम् वैदूर्यगुलिकाचितम् विशीर्णम् पतितम् भूमौ कवचम् कस्य काञ्चनम् छत्रम् शतशलाकम् च दिव्यमाल्योपशोभितम् भग्नदण्डमिदम् सौम्य भूमौ कस्य निपातितम् काञ्चनोरश्छदाश्चेमे पिशाचवदनाः खराः भीमरूपा महाकायाः कस्य वा निहतारणे दीप्तपावकसङ्काशो द्युतिमान् समरध्वजः अपविद्धश्च भग्नश्च कस्य साङ्ग्रामिको रथः रथाक्षमात्रा विशिखास्तपनीयविभूषणाः कस्येमे निहता बाणाः प्रकीर्णा घोरदर्शनाः शरावरौशरैः पूर्णौ विध्वस्तौ पश्य लक्ष्मण प्रतोदाभीषु हस्तोऽयम् कस्य वा सारथिर्हतः पदवीपुरुषस्यैषा व्यक्तम् कस्यापि रक्षसः वैरम् शतगुणम् पश्य ममतैर्जीवितान्तकम् सुघोरहृदयैः सौम्य राक्षसैः कामरूपिभिः हृतामृता वा वैदेही भक्षिता वा तपस्विनी न धर्मस्त्रायते सीताम् ह्रियमाणाम् महावने भक्षितायाम् हि वैदेह्याम् हृतायामपि लक्ष्मण के हि लोके प्रियम् कर्तुम् शक्ताः सौम्यममेश्वराः कर्तारमपि लोकानाम् शूरम् करुणवेदिनम् अज्ञानादवमन्येरन् सर्वभूतानि लक्ष्मण मृदम् लोकहिते युक्तम् दान्तम् करुणवेदिनम् निर्वीर्य इति मन्यन्ते नूनम् माम् त्रिदशेश्वराः माम् प्राप्य हि गुणो दोषः संवृत्तः पश्य लक्ष्मण अद्यैव सर्वभूतानाम् रक्षसामभवाय च संहृत्यैव शशिज्योत्स्नाम् महान् सूर्य इवोदितः संहृत्यैव गुणान् सर्वान् मम तेजः प्रकाशते नैव यक्षा न गन्धर्वा न पिशाचा न राक्षसाः किन्नरा वा मनुष्या वा सुखम् प्राप्स्यन्ति लक्ष्मण ममास्त्रबाणसम्पूर्णमाकाशम् पश्य लक्ष्मण असम्पातम् करिष्यामि ह्यद्यत्रैलोक्यचारिणा सन्निरुद्धग्रहगणमावारितनिशाकरम् विप्रणष्टानलमरुद्भास्करद्युतिसंवृतम्
विनिर्मथितशैलाग्रम् शुष्यमाणजलाशयम् ध्वस्तद्रुमलता गुल्मम् विप्रणाशितसागरम् त्रैलोक्यम् तु करिष्यामि संयुक्तम् कालकर्मणा न ते कुशलिनीम् सीताम् प्रदास्यन्ति ममेश्वराः अस्मिन् मुहूर्ते सौमित्रे मम द्रक्ष्यन्ति विक्रमम् नाकाशमुत्पतिष्यन्ति सर्वभूतानि लक्ष्मण मम चापगुणोन्मुक्तैर्बाणजालैर्निरन्तरम् मर्दितम् मम नाराचैर्ध्वस्तभ्रान्तमृगद्विजम् समाकुलममर्यादम् जगत्पश्याद्य लक्ष्मण आकर्णपूर्णैर्षुभिर्जीवलोकदुरावरैः करिष्ये मैथिलीहेतोरपि शाचमराक्षसम् अनरोषप्रयुक्तानाम् विशिखानाम् बलम् सुराः द्रक्ष्यन्त्यद्य विमुक्तानाममर्षाद्दूरगामिनाम् नैव देवा न दैतेया न पिशाचा न राक्षसाः भविष्यन्ति मम क्रोधात् त्रैलोक्ये विप्रणाशिते देवदानवयक्षाणाम् लोकाये रक्षसामपि बहुधा निपतिष्यन्ति बाणौघैः शकलीकृताः निर्मर्यादानि मान् लोकान् करिष्याम्यद्य सायकैः हृतामृताम् वा सौमित्रेण दास्यन्ति ममेश्वराः तथा रूपाम् हि वैदेहीम् न दास्यन्ति यदि प्रियाम् नाशयामि जगत्सर्वम् त्रैलोक्यम् सचराचरम् यावद्दर्शनमस्या वै तापयामि च सायकैः इत्युक्त्वा क्रोधताम् राक्षस्फुरमाणोष्ठसम्पुटः मल्कलाजिनमाबध्य जटाभारमबन्धयत् तस्य क्रुद्धस्य रामस्य तथा भूतस्य धीमतः त्रिपुरम् जघ्नुषः पूर्वम् रुद्रस्येव बभौ तनुः लक्ष्मणादथ चादाय रामो निष्पीड्य कार्मुकम् शरमादाय सन्दीप्तम् घोरमाशीविषोपमम् सन्ददे धनुषि श्रीमान् रामः परपुरञ्जयः युगान्ताग्निरिव क्रुद्ध इदम् वचनमब्रवीत् यथा जरा यथा मृत्युर्यथा कालो यथा विधिः नित्यम् न प्रतिहन्यन्ते सर्वभूतेषु लक्ष्मण तथाहम् क्रोधसंयुक्तो न निवार्योऽस्म्य संशयम् पुरेव मे चारुदतीमनिन्दिताम् दिशन्ति सीताम् यदि नाद्य मैथिलीम् सदेव गन्धर्वमनुष्यपन्नगम् जगत्सशैलम् परिवर्तयाम्यहम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 64तमः सर्गः।